नमो नमः भवे भवेनाति भवे भवत्सवान् भवत्सवाय नमः वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमो कालाय नमो बलविगुणाय नमो बलाय नमो बलप्रबलवराय नमो सर्वभूतगमनाय नमो नमो अत्र विक्रान्तिदाभ्याय नमो नमः सर्वञ्जनत्वाय नमः विष्णुमहादेवरोग्याय महाकालयेश्वर स्वामिदेवताभ्याय देवदोत्याय नमो नमः महादेवताभ्यन्तराणां महादेवतायाः महाकालवैरवेश्वर स्वामिदेवताभ्यन्तराणां शुक्तोदहाय महादेवेश्वर महादेवताय अनुग्रहां देवदोभ्यां देवताः रुद्ररूपाणां रुद्ररूपां देवताभ्याय नमो नमः महादेवताभ्याय अनुग्रहां देवदोभ्याय नमो नमः हरः ओं वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमो कालाय नमो बलविगुणाय नमो बलाय नमो बलप्रबलवराय नमो सर्वभूतगमनाय नमो मनोन्मनाय नमः महादेवताभ्यन्तराणां महादेवतोभ्यायाः अनुग्रहां देवतोभ्यन्तरेण्यः महाकालवैरवेश्वर स्वामिदेवताभ्याय नमो नमः महादेवताभ्यायाः महादेवतोभ्यन्तरेण्यः हरः ओं महादेवो समान्तरोदयः सदाभ्यन्तरं भूतदीपो लोकसुधाः महादेवताभ्यायाः महाराजुकालदेवताभ्यन्तराणां देवतोभ्यन्तरेण्यः महाकालवैरवेश्वर स्वामिदेवताभ्याय नमो नमः अनुग्रहां देवतोभ्यायाः अनुग्रहदेवताभ्याय महाकालवैरवेश्वर स्वामिदेवताभ्यन्तराणां अनुग्रहां देवतोर्भुञ्जतानां रुद्ररूपाभ्याय नमो नमः महादेवतानां महाकालवैरवेश्वर स्वामिदेवताभ्याय महादेवतानां अनुग्रहां देवतोभ्यानाम् अनुग्रहां देवताय रुद्ररूपां देवतोभ्याय नमो नमः महादेवताभ्याय महानुग्रहां देवतोभ्याय नमो नमः हरः ओं महादेवताभ्यन्तद्वारां दुर्शां कृष्णपुष्टां कृष्णेः ईश्वरे गुं सर्वभूतानां तामिनोत्पयें श्रियं महादेवताभ्याय परिमलगन्धां धारयामि महादेवतोभ्याय नमो नमः कुङ्कुमाचूर्णं धारयामि महादेवताभ्याय महाकालवैरवेश्वर स्वामिदेवताभ्याय नमो नमः हरः ओं परिमलगन्धां धारयामि महादेवतोभ्याय अनुग्रहां देवताभ्याय नमो नमः